ॐ श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नृसिंहसरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मतृगामी सनोऽवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामी सनोऽवतु शरणागतदीनार्ता परित्राणपरायणं नारायणं विभुं वन्दे स्मतृगामी सनोऽवतु सर्वानर्धहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामी सनोऽवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोऽवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मतृगामी सनोऽवतु सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मतृगामी सनोऽवतु जन्मसंसारबन्धघ्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामी सनोऽवतु जयलाभाय सकाम दातुर्दत्तस्य यस्तवं भोगमोक्षप्रदस्येमं प्रपठेत् सत्कृती भवेत् भोगमोक्षप्रदस्येमं प्रपठेत् सत्कृती भवेत्। श्री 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 अष्टलक्ष्मी स्तुतिः। रथमध्यामस्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहं। धनमग्निर्धनं वायु धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहं। पृथ्वीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहं। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहं। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्तीं च सन्ताना लक्ष्मीं देवीं नमाम्यहं। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहं। नित्यसौभाग्यसौशील्यं वरलक्ष्मी ददाति या प्रसन्नां श्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहं। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं। सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिरपि सम्पदां सच्चिदानन्दपूर्णत्वं अष्टलक्ष्मीस्तुतेर्भवेत्। सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मीस्तुतेर्भवेत्।